सर्वेभ्यो नमस्कारः। अस्माकं सप्ताह प्रवचन कार्यक्रमे आह्वानं स्वागतं व्याहरामि। यदा वयं प्रति सप्ताहे कुर्मः तथैव अस्मिन् सप्ताहे अपि भारतमातुः प्रति भक्तिप्रदर्शनं कर्तुं वन्दे मातरं गायामः। तदनन्तरम् अस्माकं सनातनधर्मम् अनुसृत्य श्लोकान्नपि वयं गायामः। आगच्छन्तु। अस्माकं मध्ये अत्र विशालाक्षीमहोदये अस्ति। विशालाक्षीमहोदये आगच्छन्तु कृपया। वन्दे मातरं गायन्तु, तदनन्तरं प्रारम्भ श्लोकान्नपि गायन्तु महोदये। वन्दे मातरम् वन्दे मातरम् सुजलां सुफलां वलयजशीतलां शस्यश्यामलां मातरम् वन्दे मातरम् शुभ्रज्योत्स्नां पुलकितयामिनीं पुल्लकुसुमितद्रुमदलशोभिनीं सुहासिनीं सुमधुरभाषिणीं सुखदां वरदां मातरं वन्दे मातरम् वन्दे मातरम्। नाउ वी विल मेडिटेट फॉर अ मिनट एंड देन वी विल चैंट ओमकार फॉर 3 टाइम्स। सो प्लीज क्लोज योर आईज, फोकस ऑन योर ब्रेथ। ॐ गणान् त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत् आनशृण्वन्नोतिभिः सीदसादनम्। ॐ श्रीमहागणाधिपतये नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु। ॐ श्रीमहासरस्वत्यै नमः। गुरुरेव गतिर् गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरुः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणम्।
सूत्र भाष्य कृतौ वंदे जी भगवन्तो पुनः पुनः ईश्वरो गुरुरात्मेति मूर्ति भेद विभागिने व्योमवद् व्याप्त देहाय दक्षिणा मूर्तये नमः। असतो मा सद्गमया तमसो मा ज्योतिर्गमया मृत्योर्मा अमृतं गमया। ओम शांति शांति शांति। मातृदेवो भव पितृदेवो भव आचार्य देवो भव अतिथिदेवो भव। ओम सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। श्री गुरुभ्यो नमः। हरि ओम। अस्तु महोदय, धन्यवादः। वयं सर्वे पुनः अस्माकं गुरुवर्यं नरेन्द्रकाप्रेवर्यं अत्र आह्वयामः। नरेन्द्रकाप्रेवर्यः संस्कृतभारत्याः गौरव अध्यक्षः, घनपाठी, वेदपण्डितः। अहं नरेन्द्र कापरे वर्यं प्रार्थयामि। महोदय, पादस्पर्शं कृत्वा प्रार्थयामि, कृपया अस्माकं भवतः प्रवचनम् आरम्भं करोतु इति। धर्मदृढस्तब्धमूलः वेदस्कन्धः पुराणशाखाढ्यः ऋतुकुसुमः मोक्षफलः मधुसूदनपादपो जयति। नमस्सर्वेभ्यः। प्रायः मासद्वयानन्तरं पुनः अहम् उपस्थितः। अहो भाग्यम्, मध्ये काले श्रीमान् ओगेटी कृपालु महोदयः श्रीमद्भगवद्गीता चिन्तनम् अस्मान् बोधितवान्। तस्मै महोदयाय कृतज्ञतापूर्वकं प्रणामं निवेद्य उपस्थितान् सर्वान् वेदसंस्कृतिसमिति द्वारा समायोजिते अस्मिन् भानुवासरीय संस्कृतमाध्यमेन शास्त्रचिन्तनपरम्परायां विशिष्य अद्य सुलभसंस्कृतं संस्कृतसम्भाषणस्य अभ्यासः केषाञ्चन अंशानां चिन्तनम् एवं प्रकारेण अद्यतनसत्रं भवतु इति प्रातः वेदसंस्कृतिसमितेः मुख्यः निर्वाहकः श्रीमान् अखिलप्रभाकरमहोदयः सूचितवान्। तदनुसारेण इदानीं वयम् आरम्भं कुर्मः। भगवद्गीतायाः विषये सर्वे जानन्ति। अहो भाग्यं यत् अनेके ज्येष्ठाः विद्वांसः चिन्तकाः साधकाः अत्र उपस्थिताः। तेषां पुरतः सामान्य इव अहं केवलं संस्कृतं
संस्कृत संभाषण मिशेण उपस्थितः सप्तदश अध्यायस्य सप्तदशतमस्य अध्यायस्य चिन्तनाय अद्य अवकाशः अस्ति। तत्पूर्वं किञ्चित् भगवत् स्मरणं। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। मन्ये एकवारं यतोहि लघु अध्यायः एकवारम् अध्यायस्य पठनं कृपया सावधानतया सर्वे सभायां मौनं धृत्वा किञ्च स्वगृहे उच्चरवेण एव पठामः। इदानीं सप्तदशाध्यायस्य आरम्भः। अथ सप्तदशोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहोरजस्तमः त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुः सत्त्वबलारोग्यसुखप्रीतिविवरधनाः रस्यास्निग्धास्थिरा हृद्याः आहाराः सात्विकप्रियाः कट्वं ललवणात्युष्णतीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टाः दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामपि प्रियम् अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य इज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् इज्यते भरतश्रेष्ठ तं यज्ञं विद्धिराजसं विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणम्। देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवम्
ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं जयत स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादस्तौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवं मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदारतं दातव्यमिति यद्दानं दीयतेऽनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिकीर्तिं तद्दानं राजसं स्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञानम् तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्ते वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपःक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते हस्ते कर्मणि तथा सच्छब्दः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं तपस्तप्तं कृतं जयतु असदित्युच्यते पार्थ न च तत्प्रेत्यनो इह ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः श्रीकृष्णार्पणमस्तु। एवं प्रकारेण श्लोकानां वाचनं पठनं भवति चेत् श्रवणाय पठनाय सुखकरम् आनन्ददायकं भवति। सर्वे अष्टाविंशतिश्लोकाः अनुष्टुप् छन्दसि सन्ति। अनुष्टुप् छन्दसि श्लोके द्वात्रिंशत् अक्षराणि भवन्ति, चत्वारः पादाः भवन्ति।
एकैकस्य पादस्य अष्टौ अष्टौ अक्षराणि भवन्ति। चतुर्णां पादानाम् आहत्य द्वात्रिंशत् संख्याकानि अक्षराणि भवन्ति। तेषां पठनसमये एवं प्रकारेण अष्टाक्षरान्ते पादान्ते विरामे कृते सति सुखेन पठनं सम्भवति। तथैव पठनसमये यथा वयम् अक्षराणि अवगत्य पठामः, ततः परं यदि पदानि अवगत्य पठामः तर्हि आनन्दः अर्थबोधः भवति। पदानि कदा मनसि आगच्छन्ति तर्हि यदा विभक्ति ज्ञानं भवति, तथैव समासस्य सन्धीनाञ्च विवेकः भवति। अवश्यं भगवद्गीता पठनार्थं सन्धिज्ञानम् आवश्यकं भवति। सन्धिज्ञानपुरस्सरं यदि पठामः पठनं सुलभं भवति। एवं प्रकारेण अस्तु, पठनविषये एतावत्त्वा इदानीं वयम् अस्मिन् अध्याये त्रिविधा श्रद्धा कीदृशी भवति इति प्रतिपादितमस्ति। श्रद्धा त्रिविधा अस्ति। यस्य यादृशी श्रद्धा सः तादृशः एव भवति। श्रद्धानुसारं तस्य जीवनं भवति। तस्य जीवनदर्शनेन तस्य श्रद्धा कीदृशी इति अवगन्तुं शक्यते। यदि वयम् अस्य विषयस्य चिन्तनं कुर्मः तर्हि पूर्वस्मिन् षोडशे अध्याये अन्तिमे प्रकरणे भगवान् अर्जुनं प्रति त्रिविधं नरकस्येदं द्वारन्नाशनमात्मनः इति उक्त्वा आत्मनः नाशाय त्रीणि द्वाराणि नरकगामिनि, नरकगमनम् इत्यस्य अर्थः अत्यन्तं नीचजीवनम्, अत्यन्तं दुःखकरं जीवनं, नरकं न्यरकं नीचैर्गमनं नास्मिन् रमणस्थानम् अल्पमप्यस्ति इति निरुक्तस्य प्रथमे अध्याये महर्षिः यास्कः वदति। तेन सर्वेषां मनसि भयं भवति, ओहोहो अहं यत् करोमि, अहं यद् आचरामि, अहं यद् वदामि, किम् अनेन अहं नरकं गमिष्यामि वा? अहं तु उत्तममेव आचरन् अस्मि इति तस्य मनसि भावः। तदर्थम् अन्ते पुनः भगवान् वदति, तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितु। किं कार्यं किम् अकार्यम् इति विषये निर्णयः मम बुद्धेः लोकानां न भवति, अपि तु शास्त्रमेव तत्र प्रमाणं भवति। यः शास्त्रं ज्ञात्वा कर्म करोति
सः नरकगामी न भवति इति उक्त्वा यदि कश्चन शास्त्रं विरुध्य स्वेच्छया प्रवर्तते तर्हि सः नरके पतति। तस्य कृते उक्तं न स सिद्धिमवाप्नोति न सुखं न पराङ्गतिं। शास्त्रविधिम् उत्सृज्य स्वेच्छया यः आचरति तस्य जीवने सिद्धिः न भवति, सुखम् अपि न भवति, उत्तमां गतिम् अपि सः न प्राप्नोति। अतः शास्त्रविधानं ज्ञात्वा किं कार्यं किम् अकार्यम् इति सम्यक् विचिन्त्य तत्र यत् कार्यं तदेव कुरु, तदेव कर्तव्यं, तेनैव तव नरकगमनं न भवेत्, नाम दुःखजीवनं न भवेत्। एवं भगवान् गते अध्याये अन्ते उक्तवान्। तेन आधारेण अत्र सप्तदशे अध्याये आरम्भे अर्जुनस्य प्रश्नः, ये शास्त्रविधिम् उत्सृज्य यजन्ते, अत्र भगवतः कथनम् एकविधमस्ति, अर्जुनस्य प्रश्नः किञ्चित् भिन्नः एव। ये शास्त्रविधिं न जानन्ति किञ्च पूजनं हवनं जपादिकं कुर्वन्ति, ततश्च ते श्रद्धालवः अपि भवन्ति, तेषां श्रद्धा अस्ति, श्रद्धया एव ते पूजनं जपं होमं कुर्वन्ति। तर्हि हे भगवन्, हे कृष्ण, अत्र कृष्ण इति सम्बोधनं, हे कृष्ण, तेषां नाम शास्त्रविधिं त्यक्त्वा ये केवलं श्रद्धया कर्माणि आचरन्ति तेषां निष्ठा कीदृशी भवति? तेषां निष्ठा सात्विकी वा राजसी वा तामसी वा? नाम ते सत्त्वप्रधानाः उत रजःप्रधानाः उत तमःप्रधानाः किम् इति मां बोधयतु। शास्त्राणि अनधीत्य अतिक्रम्य स्वेच्छया इदं पुण्यम् एषः धर्मः इति मनसि कृत्वा जनाः यत् कुर्वन्ति तेन तेषां सुखं दुःखनाशः सिद्ध्यति वा? यतोहि पूर्वाध्याये एव पूर्वं कथितमस्ति खलु, एका भवति दैवीसम्पत्, एका भवति आसुरीसम्पत्। यः आसुरीं सम्पदम् अङ्गीकृत्य आचरति तस्य जीवनं दोषान्वितं भवति, अन्ते च दुःखभूयिष्ठम् अधो गमनपरं भवति। यः दैवीं सम्पदम् आश्रित्य उत्तमानि कार्याणि शास्त्रप्रतिपादितानि एव आचरति तस्य जीवनं दुःखनाशकं सुखकरं मोक्षपर्यन्त गमकं भवति। अतः मां वद,
तेषां निष्ठा कीदृशी इति प्रश्नस्य तात्पर्यम्। अत्र आदौ एव अस्माभिः स्पष्टतया ज्ञेयं भवति शास्त्रविधिम् इत्यस्य तात्पर्यं किं, शास्त्रं नाम किम् इत्यत्र बहूनां स्पष्टता न भवति। तत्र स्पष्टता आवश्यकी। शास्त्रम् इत्युक्तौ वेदः, भगवत्पूज्यपादाः शङ्कराचार्याः वेदान्तसूत्रेषु यत् तृतीयं सूत्रमस्ति शास्त्रयोनित्वात्, तस्य सूत्रस्य भाष्यावसरे शास्त्रपदस्य व्याख्यानं कृतवन्तः। शास्त्रं ऋग्वेदादिः इति ते स्पष्टतया बोधितवन्तः। शास्त्रं नाम ऋग्वेदः, यजुर्वेदः, सामवेदः, नाम कुरु, कर्तव्यं, लाभदायकम् इति यस्य कर्मणः विषये वेदः वदति। सः विधिः यस्य विषये, यस्य कर्मणः, येषां कर्मणां विषये वेदः, एवं मा कुरु, एवं मा कुरु, एवं मा कुरु, इदं मा कुरु इति वदति, नाम अशास्त्रं, शास्त्रविरुद्धं। सः अधर्मः, तेन सुखं न भवति, तेन पुण्यं न लभते। एवं शास्त्रशब्देन वेदः, शास्त्रविधिः नाम वेदेन कर्तव्यत्वेन विहितं यत् कर्म, तस्य कर्मणः आचरणं नाम शास्त्रविधिना आचरणं, शास्त्रविधिः। शास्त्रविधिम् अज्ञात्वा अथवा अश्रद्धया, अज्ञानेन, अलसत्वादिगुणैः, कुसङ्गेन, लोभादिकारणैः वेदप्रतिपादितम् अकृत्वा तद्भिन्नं स्वेच्छया यदि कश्चन किमपि आचरति तस्य मनसि श्रद्धा भवतु नाम, तथापि तत् फलदायकं भवति वा न वा इति अर्जुनस्य प्रश्नः। इदानीं तस्य समाधानं वदति श्रीभगवान् उवाच, त्रिविधा भवति श्रद्धा, देहिनां सा स्वभावजा, सात्विकी राजसी चैव, तामसी चेति तां शृणु। तेषां निष्ठा कीदृशी, का निष्ठा इति प्रश्नः। तस्य समाधानं भगवान् वदति, तेषां श्रद्धा त्रिविधा भवति, सा च श्रद्धा सात्विकी इति, राजसी इति, तामसी इति, एवं त्रिविधा श्रद्धा भवति। तत्र स्वभावजा तस्य श्रद्धा कीदृशी, तस्याः एव अत्र प्राधान्यम्। श्रद्धा यथा स्वभावजा भवति तथा संस्कारजा अपि भवति, तथा सत्सङ्गजा अपि भवति। शास्त्रज्ञानेन उत्पन्ना श्रद्धा एकविधा भवति, सत्सङ्गेन उद्भूता श्रद्धा अन्यविधा भवति। स्वभावतः नाम ये आत्मगुणाः, ये च पूर्वजन्मनि इहजन्मनि च संस्काराः, तेषां कारणेन नाम प्रकृतिसिद्धाः ये गुणाः,
तान गुणान आधारीकृत्य श्रद्धा सा भवत्, तत्र स्वभावजा श्रद्धा स्थिरा भवति, सा कदापि न नश्यति, सा अवश्यं प्रकाशिता भवति, सा च त्रिविधा भवति। एवं या त्रिविधा श्रद्धा, तस्याः त्रिविधश्रद्धायाः आधारः कः इत्युक्तौ अग्रे भगवान् वदति, सत्त्वानुरूपा सर्वस्य श्रद्धा भवति। हे भारत, सर्वस्य नाम प्रत्येकस्य मनुष्यस्य श्रद्धा भवति, सा च श्रद्धा तस्य सत्त्वानुरूपा भवति। नाम यस्य मनुष्यस्य सत्त्वं यादृशं तस्य मनुष्यस्य श्रद्धा तादृशी। सत्त्वं नाम अन्तःकरणं, चित्तं, मनः, बुद्धिः, अहंकारः, एते चत्वारः मिलित्वा अन्तःकरणम् इति वदामः। तर्हि यादृशं तस्य सत्त्वं तादृशी तस्य श्रद्धा। सत्त्वभिन्ना या श्रद्धा दृश्यते सा तु केवलं प्रासंगिकी, तात्कालिकी, विनाशशालिनी, परिवर्तिनी च भवति। प्रत्येकः अपि मनुष्यः मम सत्त्वं कीदृशं, मम अन्तःकरणं कीदृशं, मम अन्तःकरणं सात्विकं चेत् मम श्रद्धा सात्विकी, मम अन्तःकरणं राजसं चेत् मम श्रद्धा राजसी, मम अन्तःकरणं तामसं चेत् मम श्रद्धा तामसी। एवं प्रकारेण सत्त्वभेदेन नाम अन्तःकरणभेदेन नाम अन्तःकरणे ये गुणाः सन्ति तेषां गुणानां प्राधान्यबलेन श्रद्धा अपि तादृशी भवति। तस्मादेव केवलं मित्रसंगेन सर्वमपि जनाः न आचरति, तत्र विरक्तो भवति अथवा त्यजति अथवा दूरं गच्छति। यदि तस्य सत्त्वमेव तामसं स्यात् तर्हि सः तत्र लग्नः भवति, तत्र आसक्तः भवति, तस्य सेवनं करोति। अन्तःकरणानुगुणं यत्र वातावरणं भवति, यत्र च मित्राणि भवन्ति, तत्रैव तस्य प्रवृत्तिः, तैस्सह एव तस्य दृढः सम्बन्धः भवति, मित्रसम्बन्धः। सर्वेषां मनः सर्वत्र समानं न भवति। यस्य मनः सात्विकं तस्य सात्विकमनांसि येषां तैस्सह एव मित्रता सिद्ध्यति। यतोहि मित्रतायाः विषये एकं सूत्रं वदन्ति, मित्रता कुत्र भवति इति। तत्र वदन्ति समानशीलव्यसनेषु सत्यम्, येषां शीलं व्यसनं च समानं भवति तेषाम् एव मैत्री भवति। तात्पर्यं किम्? अन्तःकरणम् आधारः अस्माकं श्रद्धायाः, अस्माकं श्रद्धा सात्विकी वा, मम श्रद्धा राजसी वा, मम श्रद्धा तामसी वा, इत्यत्र आधारः अन्तःकरणम्। तदाधारेण एव मम निष्ठा, नाम कुत्र मम मनः स्थिरं भवति। सात्विके आहारे कर्मणि मम मनः स्थिरं भवति वा, राजसे
कर्मणि राजसे आहारे मम मनम स्थिरः भवति वा तामसेवा इति तदनन्तरं निष्ठा भवति किञ्च निष्ठायाः पूर्वं त्रिविधा श्रद्धा भवति सा च त्रिविधा श्रद्धा अन्तःकरणाधीना अन्तःकरणानुसारेण विभिन्ना श्रद्धा भवति यतो हि सिद्धान्तं प्रतिपादयति भगवान् श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः श्रद्धामयोऽयं पुरुषः एषः सिद्धान्त यः कोऽपि वा यत्र कुत्रापि वा यस्मिन् कस्मिन् अपि वा काले भवतु तस्य समग्रं चिन्तनम् आचरणं तस्य प्रीतिः तस्य अनुरागः श्रद्धा आधारेण भवति पुरुषः श्रद्धामयः श्रद्धाहीनः कोऽपि न भवति श्रद्धा इत्यस्य स्वरूपं यदि पश्यामः पूर्वमपि मया कदाचित् कथितं शरत् नाम सत्यं सत्यस्य धारणम् एव श्रद्धा या सत्यं बिभर्ति सा श्रद्धा सत्यं वेदप्रतिपादितं भगवत्स्वरूपं भगवच्चिन्तनं तदेव सत्यम् अन्यत् सर्वम् असत्यं खलु प्रपञ्चे केवलं परमात्मा अस्ति ईश्वरः अस्ति एतदेव सत्यं संसारः अस्ति जीवनम् अस्ति शरीरम् अस्ति एतत् सर्वं सत्यं नैव भवति यतोहि एतत् सर्वम् अनित्यम् एतत् सर्वं परिवर्तनशीलम् एतत् सर्वं विकारयुक्तम् अतः सत्यं नाम केवलं परमात्मा एव तस्मात् ब्रह्मादयः भगवन्तं स्तोतुं यदा आगताः तदा ते भगवत्स्तुतिम् एवं कृतवन्तः सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं हृतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः एवं प्रकारेण तदर्थमेव सत्यं वद एषः प्रथमः आदेशः सत्यभाषणस्य सिद्ध्यर्थं धर्मञ्चर सत्यं वद एषः एव मुख्यः आदेशः अस्तु तर्हि श्रद्धामयोऽयं पुरुषः नाम सः कथं सत्यम् अवगच्छति कीदृशं सत्यं सः अवगच्छति कीदृशं सः स्वीकरोति कीदृशं सत्यं सः इच्छति कीदृशं सत्यं प्राप्तुं प्रयतते एतत् सर्वमपि स्पष्टीकरणाय पर्याप्तं भवति अस्य श्रद्धा कीदृशी इति यतोहि यस्य यादृशी श्रद्धा सः तादृशः एव अस्ति यो यच्छ्रद्धस्स एव सः एवं प्रकारेण उक्त्वा सामान्यतया कथं तेषां प्रीतिः भवति सात्विकानां प्रीतिः कीदृशी राजसानां प्रीतिः कीदृशी तामसानां प्रीतिः कीदृशी इति तस्य स्पष्टता
अग्रिमे श्लोके बोधयन् सात्विकाः देवान् यजन्ते राजसाः यक्षरक्षांसि यजन्ते तामसाः जनाः अन्ये जनाश्च प्रेतान् भूतगणाञ्च यजन्ते अत्र पश्यन्तु प्रेतान् भूतगणान् च अन्ये एवं पदानि सन्ति यदि पदानाम् अवगमनं न भवेत् तर्हि प्रेतान् भूतगणांश्च अन्ये अत्रश्च नाम किम् अन्ये नाम किम् एवं बहुक्लेशः भवति अतः सन्धिज्ञानम् आवश्यकम् एवं प्रकारेण येषां देवकर्मणि प्रीतिः ते सात्विकाः स्वकामनासिद्ध्यर्थं वा स्वसुखार्थं वा ये यक्षोगणः रक्षोगणः इति केचन देवगणाः एव तेषां पूजनादिकं कुर्वन्ति ते राजसाः ये भूतगणान् भूतानां पूजनं कुर्वन्ति गणेन पिशाचादयः एवं कुर्वन्ति प्रेतानां पूजनं कुर्वन्ति ते तामसाः एवं तत्रापि यत्र शास्त्रज्ञानं न भवति ते घोरं तपः तप्यन्ते घोरं तपः तप्यन्ते सामान्यं तपः न आचरन्ति घोरं तपः तप्यन्ते शरीरकष्टम् अनुभवन्ति आहारविषये विहारविषये निद्राजागरणादिविषये शीतोष्णसहनविषये बहु कष्टम् अनुभवन्ति इदञ्च मम महत्तपः इति भावयन्ति तत्रापि मनसि दम्भः भवति नाम दर्शनार्थम् आचरणम् अहङ्कारः अपि भवति ओहो अहम् एतावत् कुर्वन्नस्मि एवम् अन्यः कोऽपि करोति वा अवश्यम् अहं सफलो भवामि अहम् अन्येभ्यः ज्येष्ठः श्रेष्ठः तत्रापि पुनः कामः भवति मम कार्यम् अवश्यं सेत्स्यति सिद्ध्यति सिद्ध्यत्येव तत्र अनुरागः अपि भवति ओहो पश्यतु मम कीदृशं जीवनमस्ति अहं कथं शीतो जलेन स्नानं कुर्वन्नस्मि अहं कथम् आहारं सेवनं कुर्वन्नस्मि एषः एव आहारः उत्तमः एष एतदेव जीवनविधानम् उत्तमम् एवं प्रकारेण तत्र रागः अपि भवति तत्र च बलेन अत्यन्तं श्रमेण तथा च बलप्रयोगेण आचरति किञ्च तत्सर्वं शास्त्रविरुद्धं भवति वेदविरुद्धं भवति तेन अधिकः लाभः न भवति अपि तु किं भवति तदग्रे वदन्ति कर्षयन्तः शरीरस्थं भूतग्रामम् अचेतसः मां चैव अन्तःशरीरस्थं तान् विद्यासुरनिश्चया अचेतसः भूतग्रामं शरीरस्थं कर्षयन्तः नाम यानि कर्मेन्द्रियाणि वा ज्ञानेन्द्रियाणि वा ये च शरीरस्य अवयवाः वा तेषां सर्वेषां कष्टं भवति कष्टेन इन्द्रियेभ्यः शरीरावयवेभ्यः कार्यं कारयति स्वयं दुःखितो भवति अत्यन्तं श्रान्तो भवति न केवलं स्वयं श्रान्तो भवति अपि तु
अन्तःशरीरस्थं मां च एव कर्षयन्त सर्वेषामपि अन्तःशरीरे अन्तःकरणे परमात्मनः अपि वासः अस्त्येव खलु शरीरे विद्यमानं परमात्मानमपि कर्षयन्ति क्लेशं जनयन्ति तस्मै अपि सम्यक्तया अनवगत्य तस्य आराधनं तस्य सुखाय सेवनम् इत्यादिकं न कुर्वन्ति एवं ये अत्यन्तं घोरं तपः तप्यन्ते तान् असुरनिश्चयान् विद्धि ते सर्वे असुराः इति जानीहि असुराः नाम रजोगुणभूयिष्ठाः तमोगुणभूयिष्ठाः इति सात्विकाः इत्युक्तौ देवाः असुराः नाम यद्यपि राजसः तामसः उभौ अपि अशास्त्रम् एव कुर्वन्ति किञ्च तयोर्द्वयोर्मध्ये अपि सूक्ष्मः महान् भेदः भवति गृहस्थे जीवने वयं पश्यामश्चेत् तमोगुणः अधिकः न भवति किञ्च ते सात्विकाः इत्यपि नास्ति अपि तु राजसाः भवन्ति ते स्पष्टतया सात्विकाः इति न भवन्ति स्पष्टतया असुराः इत्यपि न भवन्ति नाम दैवाः वा असुराः वा स्पष्टतया न भवन्ति अपि तु मिश्रणं भवति यतोहि दैवीगुणसम्पद् यस्य तस्य गौरवः तस्य सम्मानः तस्य सुखं तस्य कीर्तिः दृश्यते अतः तत्सति किञ्च तदर्थं यः त्यागः यत् सहनं यः विवेकः तत्तु नास्ति अनेकानि फलानि अनेकानि सुखानि अपेक्षितानि भवन्ति तदर्थं तामसिकानां ये मार्गाः यानि आचरणानि तदपि आचरन्ति तत्रैव भवति दम्भः आचरणम् एकं भवति दर्शनम् अन्यथा भवति तान् सर्वान् आसुराः इति चिन्तयतु एवं प्रकारेण उक्त्वा तर्हि कथम् एषः राजसः वा तामसः वा सात्विकः वा कथम् अवगन्तव्यं तर्हि तदर्थम् अग्रे उपायान् वद तस्य मनः केन प्रसन्नं भवति तस्य मनः स्वयं कुत्र धावति तस्य स्वभावतया किं रोचते एतत् सर्वं यदि वयम् अवगच्छामः तेन ज्ञातुं शक्यते अतः अग्रे अस्मिन् अध्याये तस्य आहारः तथैव तेषां यज्ञाः तेषां तपः तेषां दानम् इत्यादिकं कथं भवति इति वदति तर्हि यज्ञः तपः दानम् त्रिविधः आहारः त्रयाणां प्रियः भवति सात्विकानां प्रियः आहारः राजसानां प्रियः आहारः तामसानां प्रियः आहारः तर्हि कः आहारः प्रियः अनेन तस्य सत्त्वं कीदृशम् इति वयं ज्ञातुं शक्नुमः लोके
कौशलं कीदृशं भवति, वाक्चातुर्यं कीदृशं भवति जनानाम् इत्युक्तौ तमोगुणमिश्रितम् आहारं सात्विकाहारमिव कथयितुं ते प्रयतन्ते. तस्मादेव तत्र स्पष्टता आवश्यकी. लक्षणं वदति भगवान्, आयुस्सत्त्वबलारोग्यसुखप्रीतिविवर्धनाः रस्याः स्निग्धाः स्थिराः हृदयाः आहाराः सात्विकप्रियाः. एवं ये आहाराः भवन्ति ते सात्विकानां प्रियाः भवन्ति. आहारः रस्यः भवेत्, आहारः स्निग्धः भवेत्, आहारः स्थिरः भवेत्, आहारः हृदयः भवेत्. एते चत्वारः आहारस्य अङ्गभूताः गुणाः. एते चतुर्विधाः आहारः सात्विकस्य जनस्य कथं लाभं जनयन्ति अथवा प्रीतिं जनयन्ति, तदर्थं पूर्ववाक्यं येन आयुः रक्षितं भवति, येन सत्त्वं बलम् आरोग्यं सुखं च वर्धते, वर्धनाः प्रीतिं च वर्धते. आयुषः सत्त्वस्य बलस्य आरोग्यस्य सुखस्य प्रीतेश्च वर्धनम् येन आहारेण भवति सः सात्विकः आहार. अत्र कः रसः, कः स्पर्शः इति किमपि नोक्तं. येन आहारेण एतत् सर्वं सिद्ध्यति सः सात्विकः आहार. रसयुक्तः भवेत्, स्नेहयुक्तः भवेत्, स्थिरः भवेत्, हृद्यः भवेत्. एतेषां पारिभाषिकशब्दानां स्पष्टार्थबोधाय आयुर्वेदस्य आहारप्रकरणम् अवश्यम् अनुसन्धेयं भवति. तत्रैव एतेषां विशेषाणां विस्तरेण ज्ञानं भवति. तत्रापि पदार्थानां स्वाभाविको गुणः, पदानां परस्परमेलनजन्यः गुणः, ततश्च निर्मितस्य पदार्थस्य सम्पर्केण अथवा स्पर्शेन उत्पन्नः कश्चन गुणः, तेन अपि तस्य सात्विकत्वं वा राजसत्वं वा तामसत्वं वा सिद्ध्यति. अस्तु, एवं सात्विकानाम् उक्त्वा अग्रे सात्विकानाम् आहारविषये पठनेन स्पष्टबोधः कोऽपि नास्ति. तदर्थम् अग्रे राजसानाम् आहारः कीदृशः इति अग्रे उक्तवन्तः, तेन स्पष्टबोधः भवति. कटु अम्ल लवण अत्युष्ण तीक्ष्ण रूक्षविदाहि एवं ये पदार्थाः भवन्ति, भोजनपदार्थाः भोज्यपदार्थाः, एते सर्वे यस्य राजसं सत्त्वं भवति, यः रजोगुणसम्पन्नः भवति, यः राजसः भवति, तस्य ईदृशाः आहाराः इष्टाः भवन्ति. राजसस्य इष्टाः, राजसस्येष्टाः, अकार इकारयोः मेलनेन एकारो जातः. राजसस्य इति पदम्, इष्टाः इति पदं, विसर्गस्य लोपः जातः. अग्रे यतोहि दकारः अस्ति. आहाराः राजसस्य इष्टाः, एवं प्रकारेण अत्र पदानि भवन्ति. सुलभसंस्कृतम् इत्युक्तौ
एवं प्रकारेण पदस्वरूपज्ञानपूर्वकं यदि पठामः तर्हि सुलभं भवति, अथवा राजसस्येष्टा राजसस्येष्टा कुत्रापि नागतं खलु एवं पदं, तर्हि किं यथा रमा तथा इदं स्त्रीलिङ्गे प्रथमा एक वा एकवचनं वा रमा रमिरमा आहार आहार नाम किं, यथा माला तथा अस्ति वा, एवं मनसि सन्देहाः भवन्ति, किमर्थं पदज्ञानं न भवति तर्हि, तदर्थं पदज्ञानम् आवश्यकम्। आहाराः राजसस्य इष्टाः तथैव सन्धिज्ञानं यथा पश्यन्तु कट्वम्ल नाम किं न जानामि, अत्र कुत्र भेदः कर्तव्यः, तर्हि कटु अम्ल कट्वम्ल टकारस्य अकारस्य च मेलनेन तत्र वकारः जायते, एवं यः विवेकः नाम उकारस्य टु टु इति कटु अम्ल तेन वकारो जातः कट्वम्ल कटु अम्ल लवण अति उष्ण अति उष्ण लवण अति उष्ण एवं प्रकारेण अत्र शब्दाः सन्ति इति अस्माकं बोधः आवश्यकः। तर्हि कटु नाम कारम् इति वदामः खलु, तन्नाम कटु। अम्लं नाम सर्वे जानन्ति, यथा चिञ्चा भवति अपक्वम् आम्रफलं भवति तस्य रसः, सः नाम आम्लरसः। लवणं सर्वे जानन्ति एव। तदनन्तरम् अति उष्ण, यथा चायं जनाः पिबन्ति अति उष्ण भवति, तथैव तीक्ष्ण, यः आहारः तीक्ष्णः भवति। आहारस्य तीक्ष्णता नाम किं, यः कोऽपि रसः वा भवतु तस्य मात्रा यदि अत्यधिका भवति तर्हि नाम तीक्ष्णं कटुः, तीक्ष्णं लवणं, तीक्ष्णम् आम्लं, तीक्ष्णं मधुरम्। अत्र तु त्रयः एव रसाः सूचिताः, षड्रसाः भवन्ति खलु, अत्र के त्रयः न सन्ति, तर्हि मधुररसः अत्र नास्ति, तथैव कषायरसः नास्ति, एवं तिक्तरसः नास्ति। यतोहि तिक्ते प्रीतिः न भवति, मधुरः सामान्यतया सात्विकः भवति, कषायरसस्य पदार्थाः एव अत्यल्पाः भवन्ति, अतः प्रधानतया भोजने त्रयः एव रसः जनानां भवन्ति, कटुरसः आम्लरसः लवणरसः एव। तर्हि एवं केवलं रुचिकरं रसान्वितं येषां भोजनं तत्सर्वं राजसं भोजनम् इति भगवतः आशयः। ये सात्विकाः भवन्ति तत् तस्य कटुत्वं वा तस्य आम्लत्वं वा तस्य लवणत्वं वा न पश्यन्ति, ते तु केवलं तस्य रस्यत्वं स्निग्धत्वं स्थिरत्वं हृद्यत्वम् अस्ति वा, तस्य आहारस्य सेवनेन आयुस्सत्त्वबलारोग्यसुखप्रीतयः वर्धन्ते वा, तावदेव पश्यन्ति ते, केवलं मनः किम् इच्छति जिह्वा किम् इच्छति तन्न पश्यन्ति तन्न चिन्तयन्ति, तत्र पश्यन्ति किमपि नावगच्छति, अवगमनम् इच्छा केवलं जिह्वायाः एव, जिह्वा केवलं चतुरङ्गुला भवति, यदा ग्रासः कण्ठे गच्छति ततः
तस्य माधुर्यं वा तस्य लावण्यं वा तस्य कटुत्वं वा किमपि न भवति। सर्वेपि रसाः केवलं जिह्वाग्रे एव जिह्वायाम् एव भवन्ति। तत्रैव तेषां बोधः अनन्तरम् अन्ननालिकाम् इति वदामः, अनन्तरम् उदरं वदामः। तत्र कीदृशः रसः, किं रसयुक्तः आहारः इति उदरं न जानाति। अतः रसस्य या प्रीतिः सा जिह्वाधीना भवति। जिह्वा मनुष्यः सात्विकः वा राजसः वा तामसः वा इति सूचयति। किञ्च एवं ये अत्यन्तं कटु आम्ललवणाः, अत्युष्णाः, तीक्ष्णाः आहाराः भवन्ति, पुनः रूक्षाः भवन्ति, पुनश्च विदाहिनः भवन्ति, ईदृशस्य आहारस्य सेवनेन फलं किं भवति? तर्हि दुःखशोक आमयप्रदाः। अस्य आहारस्य सेवनेन दुःखं भवति, शोकः वर्धते, आमयः नाम व्याधयः, सूक्ष्मव्याधिः भवति। केवलं व्याधीनां पोषणं, शोकस्य वर्धनं, दुःखस्य जननञ्च एवं प्रकारेण आहारेण भवति। अतः राजसः आहारः यस्य प्रियः सः राजसः व्यक्तिः इति अस्माभिः वक्तुं शक्यते। तथैव अग्रे वदन्ति तामसप्रियं भोजनं तामसप्रियं। यः तमोगुणसम्पन्नः भवति तस्य कीदृशे भोजने प्रीतिः भवति? तर्हि यद्भोजनं यातयामं भवति, यद्भोजनं गतरसं भवति, यद्भोजनं पूति भवति, यद्भोजनं पर्युषितं भवति, यच्च उच्छिष्टं भवति, यच्च अमेध्यं भवति, तादृशं भोजनं तामसप्रियम्। अत्र पश्यन्तु, सात्विकाहारे केवलं विवर्धनाः आहाराः, सुखस्य, सत्त्वस्य, बलस्य, आरोग्यस्य, सुखस्य, प्रीतेश्च विवर्धनाः आहाराः इति। राजसस्य इष्टाः भवन्ति एते आहाराः, किञ्च ते सर्वे दुःखशोकामयप्रदाः भवन्ति। तामसस्य तत्र इष्टत्वं किमपि न भवति, ततश्च विवर्धनं किमपि न भवति, केवलं आहारसेवनं मात्रं, विधि हीनं, रसहीनं, यातयामं, पचनं कदापि जातम्, अनन्तरं द्वितीयदिवसे वा तृतीयदिवसे वा खादति, तन्नाम यातयामं। गतरसं, यस्य रसः गतः नष्टः, पूति, यतः दुर्गन्धः आगच्छति, यस्य गन्धः नष्टः, पर्युषितं, पुराणं भोजनम्, उच्छिष्टम्, उच्छिष्टस्य विचारः एव अस्मिन् काले जने लोके न दृश्यते। तत्र ऊर्ध्वोच्छिष्टम्, अधरोच्छिष्टम्, एवम् उच्छिष्टस्य अत्यन्तं सूक्ष्मः विचारः आहारविषये पूर्वं भवति स्म, इदानीमपि केचन कुर्वन्ति। अमेध्यम्, अमेध्यं नाम मेध्यः, मेधः नाम यज्ञः, मेध्यं नाम यज्ञयोग्यम्, यज्ञार्थं यद् योग्यं तन्नाम मेध्यम्, यज्ञार्थं यत् अयोग्यं तन्नाम अमेध्यम्। इदानीं यज्ञार्थमिति कथनेन स्पष्टावबोधो न भवति, किञ्च नैवेद्यार्थं, भगवन्निवेदनार्थं यद्योग्यं तन्नाम मेध्यम्। यस्य निवेदनं भगवति वयं न कुर्मः तन्नाम अमेध्यम्। नैवेद्ये एवं न भवेत्, एवं ये पदार्थाः ते सर्वे अमेध्याः
अमेध्याः इति कारणेन ते सर्वे तामसाः। कोऽपि चायस्य नैवेद्यं न करोति, काफी बिस्किट् चॉकलेट आइसक्रीम केक इत्यादि पदार्थानां निवेदनं न भवति। निवेदनं न भवति इत्यस्य अर्थः एव सः अमेध्याः पदार्थः, तामसः तामसः पदार्थः। यदि सः तामसः पदार्थः, किञ्च तादृशे तामसे पदार्थे अस्माकं प्रीतिः, अस्य अर्थः कः? अस्माकम् अन्तःकरणं तमोगुणयुक्तम् अस्ति इत्येव तस्य अर्थः। अस्तु, एवं प्रकारेण आहारस्य विषये, एवमेव अग्रेपि अफलाकाङ्क्षिभिर्यज्ञः व्यधिदृष्टः यः युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। अफल आकाङ्क्षिभिः यज्ञः विधिदृष्टः यज्ञः दृष्टः यष्टव्यम् एव इति, एवं प्रकारेण अत्र पदानि, अथवा यज्ञो यज्ञो इति वदामः तर्हि विभक्तिषु कुत्रापि यज्ञो इति नैव भवति। यज्ञः यज्ञो यज्ञाः यज्ञं यज्ञो यज्ञान् यज्ञेन यज्ञाभ्यां यज्ञैः, यज्ञो इति कुत्रापि न भवति, दृष्टो इति कुत्रापि न भवति। यावत्पर्यन्तम् अस्माकं सन्धिज्ञानं न स्यात् तावत्पर्यन्तम् एवं श्लोकानाम् अवगमनं नैव शक्यते। तस्मात् यज्ञः तथा रामः राजमणिः इत्यस्य सन्धौ किं भवति? रामो राजमणिः। यज्ञः विधिः इत्यत्र कथं सन्धिर्भवति? यज्ञो विधिः। एवं विवेकः आवश्यकः, तदर्थं व्याकरणस्य सामान्यपरिचयः वा अत्यन्तम् आवश्यकः। विशेषतया प्राचीनं सर्वमपि साहित्यं सन्धिसमासयुक्तम् एव भवति, यतोहि सन्धयः वाचः अलङ्कारः, समासाः वाचः अलङ्कारः, परस्सन्निकर्षसंहिता इति सन्धीनां विषये पाणिनिः वदति। किञ्च संस्कृतं सुलभं, संस्कृतं मधुरम् इति बोधनाय, ख्यापनाय च संस्कृतभारती असन्धितम् असमस्तम् एव संस्कृतं पाठयति बोधयति। संस्कृतं नाम एतावदेव इति बहवः चिन्तयन्ति, किञ्च संस्कृते प्रवेशार्थं तादृशी रीतिः संस्कृतभारती स्वीकरोति स्वीकृतवती। किञ्च वस्तुतः साहित्यं नाम तत्र सन्धिः भवेदेव, समासाः भवेयुरेव, अतः अस्माभिः सन्धीनाम् अभ्यासः अवश्यं कर्तव्यः। केवलं सन्धीनां ज्ञानम् अस्ति इति कारणेन संस्कृतं कठिनं नास्ति इति अवगन्तुं शक्नुमः। केवलं सन्धीनां ज्ञानाभावे एव सन्धीनां ज्ञानं नास्ति चेदेव संस्कृतं बहु कठिनम् इति मनसि आगच्छति। सन्धिः यदि वयं ज्ञास्यामः, ओ तर्हि एतत् सर्वं सर्वं वयं जानीमः इति भवति। अतः सन्धिज्ञानपुरस्सरं समासज्ञानपुरस्सरं संस्कृतभाषायाः अभ्यासः श्रवणस्य लेखनस्य पठनस्य भाषणस्य कर्तव्यः। ये अत्यन्तं नूतनाः, तदर्थमेव ते बालाः, ये दशदिनसंस्कृतसम्भाषणशिबिरे पठन्ति, ये च भाषाप्रवेशादिकं पठन्ति, ये च प्रवेशपरिचय इत्यादिकं पठन्ति, ते सर्वे संस्कृतक्षेत्रे बालाः एव।
यद्यपि पत्राचार संस्कृत रूपेण चतस्रः परीक्षाः तदनन्तरं कोविदः इति उपाधिः अपि दीयते, किञ्च सा उपाधिरपि बालस्यैव इति अस्माभिः सर्वैः अवश्यं ज्ञातव्यम्। सन्धीनां समासानाम् उत्तमः परिचयः अवश्यं भवेत्। अस्तु, अथवा यष्टव्यमेवेति नाम किं, का विभक्तिः, कः शब्दः, किं पदं, किं रूपं, किमपि न अवगच्छामः, यष्टव्यम् एव इति, तर्हि एव इति अव्ययम्, इति अव्ययं, यष्टव्यं ल्यप् प्रत्ययान्तम् अव्ययं, ततश्च अर्थः अपि एव पदं वयं जानीमः, इति पदं जानीमः, यष्टव्यम् इति पदं जानीमः, किञ्च यष्टव्यमेव इति पदं न जानीमः। तर्हि इदम् एकं पदं नास्ति, अपि तु त्रयाणां पदानां सन्धिकारणेन समाहारो जातः यष्टव्यमेवेति। तर्हि तस्य बोधसमये यष्टव्यम् एव इति, एवमत्र त्रीणि पदानि सन्ति इति विवेकः अस्माभिः कर्तव्यः। अस्तु, फलानां काङ्क्षा न भवेत्, फलस्य इच्छा, फलस्य इच्छा अभावः, अफलाकाङ्क्षिभिः, फलाकाङ्क्षा अफलाकाङ्क्षा, येषां फलाकाङ्क्षा नास्ति ते अफलाकाङ्क्षा, येषां अफलाकाङ्क्षा भवति तैः कृतः यः यज्ञः, ते कथं यज्ञं कुर्वन्ति, तर्हि विधिदृष्टः, विधिः नाम वेदप्रतिपादितः विधिः, वेदेन यथा कर्तव्यम् इति सूचितं तथा करणं नाम विधिदृष्टं, विधिपूर्वकं करणं, तच्च पुनः कथं, तर्हि यष्टव्यम् एव, यष्टव्यं मम धर्मः, मम कर्तव्यम् इति भावनया ये मनस्समाधाय, यष्टव्यम् एव इति मनस्समाधाय, मया कर्तव्यमेव, अत्र फलं किं, जनाः किं वदेयुः, तेन मम आर्थिकः नाशः भवति, तेन मम शरीरश्रमः भवति, एवं मनसि किमपि न भवेत्, अपि तु यतः शास्त्रं वदति, वेदः वदति, अतः मम दुःखनाशाय, मम सुखाय, धर्माचरणाय, भगवत्प्रीतये अवश्यं कर्तव्यम् भावः, सः एव भावः अत्र यष्टव्यमेव इति अनेन शब्देन प्रतिपादितः। एवं यदि मनसः समाधानं न स्यात् तर्हि सः यज्ञमेव न करोति, पूजनमेव न करोति, सः वदति अत्र मम समयः वृथा भवति, दीपं प्रज्वालयामि, तत्र तैलं व्ययं भवति, तैलस्य व्ययः भवति, पुनः मम कोऽपि लाभः नास्ति, किमर्थमहं करोमि, एवं मनसि भावाः भवन्ति, तन्न भवेत्, अपि तु यष्टव्यमेव। तस्मादेव शास्त्रेषु वदन्ति श्रीपरमेश्वरप्रीत्यर्थम् एतावानेव सङ्कल्पः आवश्यकः। परमेश्वरप्रीतिः सर्वकर्मणां मूले आवश्यकी, यतोहि परमेश्वरप्रीत्या मम सर्वं सिद्ध्यति, सेत्स्यति इति विश्वासः। एवं येषां चित्ते भवति ते सात्विकाः, तादृशः यः यज्ञः, तादृशं यत् पूजनं, तादृशः जपः, तादृशं तपः, तत्सर्वं सात्विकं
इति वक्तुं शक्यते। राजसं कथं भवति? तर्हि अग्रे वदतु, अभिदम्भायतु फलं दम्भार्थमपि चैवयत्, दम्भ अर्थम अपि इज्यते भरत श्रेष्ठ तम यज्ञं विधे राजसं। तम यज्ञं राम हे भरत श्रेष्ठ, फलम अभिसंधाय यच्च दम्भार्थम अपि इज्यते तम यज्ञं राजसं विद्धि। हे अर्जुन हे भरत श्रेष्ठ, नाम ये भारते जायन्ते ते सर्वे भरताः भारताः, तेषु यः श्रेष्ठः नाम यस्य सात्विकं मनः यस्य सत्त्वगुणः यः आत्मोन्नतिम् इच्छति सः श्रेष्ठः। तस्मात् भरतश्रेष्ठ इति सम्बोधनम् अस्माकं सर्वेषां कृते अपि भवति एव। तर्हि अस्माकं कृते भगवान् किम् आदिशति? हे भरतश्रेष्ठ, दम्भार्थं मा कुरु, फलम् अभिसन्धय मा एव कृत्वा पूजनादिकं कुरु, भिन्नं सर्वं राजसविधिहीनम् असृष्टान्नं मन्त्रहीनम् अदक्षिणं श्रद्धाविरहितम्। अत्र पञ्चदोषाः प्रतिपादिताः। तर्हि पञ्चदोष अस्पृष्टं पञ्चदोषरहितं यत् कर्म तत् सात्विकम् इति वक्तुं शक्नुमः। तेन सह एते पञ्च रजसि ये द्वौ सप्तदोषान् परित्यज्य यत् हवनादिकम् अस्माभिः क्रियते तत् सर्वं सात्विकं परमेश्वरप्रीतये भवति इति सामान्यतया वक्तुं शक्यते। तर्हि प्रथम कस्य त्यागः? फलस्य त्यागः, दम्भस्य त्यागः, तदनन्तरं विधेः अनुसरणम्, अन्नस्य दानं, मन्त्राणां बाहुल्यं श्रेष्ठत्वं, दक्षिणायुक्तत्वं, श्रद्धायुक्तत्वम्, एते गुणाः, तद्भिन्नाः दोषाः, ते एव अत्र कथिताः। फलानाम् अभिसन्धानं मनसि दम्भं कृत्वा, दम्भेन, विधित्यागेन, अन्नस्य अदानेन, मन्त्रहीनं, दक्षिणाहीनं, श्रद्धाविरहितं, यत् कर्म क्रियते, यः यज्ञः क्रियते, तत् सर्वं राजसं तामसं, तत् न कर्तव्यम् इति तात्पर्यम् अस्तु। अनन्तरं त्रिविधं तपः, तद्विषये पूर्वमपि बहुवारम् अस्माभिः चिन्तितं, पुनः एकवारं स्मरणं, देवद्विजगुरुप्राज्ञपूजनम्, एकं शौचं द्वितीयम्, आर्जवं तृतीयं, ब्रह्मचर्यं चतुर्थम्, अहिंसा पञ्चमम्, एवं पञ्चकर्माणि शरीरेण आचरितं तपः भवन्ति। नाम अहं शरीरेण तपः करोमि इत्यस्य तात्पर्यं किम्? इमानि कार्याणि कर्तव्यानि, अहम् एकपादेन स्थित्वा जपं करोमि, अहं शीतं अत्युष्णं वा अतिशीतं वा मनसि अकृत्वा एव जपः करोमि, तन्नाम मम तपः, तथा न भवति। यदि शरीरेण तपः कर्तुम् इच्छति एते पञ्च गुणाः भवेयुः, इमानि पञ्च कार्याणि अवश्यं भवेयुः, देवानां, द्विजानां, गुरूणां, प्राज्ञानां पूजनम् अवश्यं कर्तुम्। एवं यत् पूजनं तन्नाम शरीरस्य तपः एव, शौचं,
पवित्रता शरीरस्य शुचिता रक्षणं नाम शारीरं तपः, आर्जवं नाम विनयः नम्रता ऋजुता, तदपि शरीरस्य तपः ब्रह्मचर्यम् अहिंसा। एवं पञ्चविधानि शारीराणि तपांसि तपः तपसि तपांसि। शौचम् आर्जवं शौचम् आर्जवं ब्रह्मचर्यमहिंसा ब्रह्मचर्यम् अहिंसा देवद्विजगुरुप्राज्ञपूजनम्। एकं पदं समासपदं देवानां द्विजानां गुरूणां प्राज्ञानां पूजनं देवद्विजगुरुप्राज्ञपूजनम्। शारीरं तप उच्यते तपः उच्यते, केवलं तप उच्यते चेत् तपोच्यते इति भवेत्, तपोच्यते इति नास्ति, इत्यस्य अर्थः एव तपः उच्यते। तत्र विसर्गस्य लोपः जातः, उकारः अवशिष्टः। एवमेव वाङ्मयं तपः अनुद्वेगकरमवाक्यं, वाक्यं वक्तव्यं तन्नाम तपः, वाङ्मयं तपः। कीदृशं वाक्यं? तर्हि वाक्यम् अनुद्वेगकरं भवेत्, वाक्यं सत्यं भवेत्, वाक्यं प्रियहितं भवेत्। ततश्च भाषणसम्बन्धे एवमस्ति, स्व अवगमनविषये स्वाध्यायाभ्यसनं, स्वाध्यायस्य अभ्यसनम्। एवं द्विविधं भवति वाङ्मयं तपः, वाण्या कथं तपः आचर्यते, तर्हि एवं प्रकारेण यद्वाक्यं वक्तव्यं तद्वाक्यं सत्यं भवेत्, तद्वाक्यं प्रियहितं भवेत्, तद्वाक्यम् अनुद्वेगकरं भवेत्। पुनश्च स्वाध्यायाभ्यासः अपि भवेत्। एवं प्रकारेण वाङ्मयन्तपः, तथैव मानसन्तपः, मानसन्तपः अपि तत्र पञ्चगुणाः, यथा शरीरस्य पञ्चगुणाः शरीरं तपः पञ्चगुणविधं पञ्चगुणात्मकं, तथैव मनःप्रसादः एकः गुणः, सौम्यत्वं द्वितीयः गुणः, मौनं तृतीयः गुणः, आत्मविनिग्रहः चतुर्थः गुणः, भावसंशुद्धिः पञ्चमः गुणः। एवं पञ्चगुणविशिष्टं यत् मनः करणं, मनसः साधनं, मनसः निग्रहः, प्रयत्नेन मनः प्रसन्नं स्यात्, प्रयत्नेन मनः सौम्यं स्यात्, प्रयत्नेन मनसि मौनं स्यात्, प्रयत्नेन आत्मविनिग्रहः स्यात्, प्रयत्नेन भावः शुद्धः स्यात्। एवं प्रकारेण प्रयत्नपूर्वकं यत् साधयामः तन्नाम तपः। एवं प्रकारेण बहवः अंशाः अद्य वयं दृष्टवन्तः, इतोपि केचन अंशाः अवशिष्टाः, किञ्च मध्ये कोऽपि न वदति इति अहं वदन् अस्मि। वस्तुतः अद्य सुलभसंस्कृतेन सम्भाषणं कुर्वन्तु प्रभाकरमहोदयस्य आशयः, अतः अहम् अत्र तिष्ठामि। इतः परं कृपया सर्वेपि यथा चिन्तनमस्ति, यच्च ज्ञातव्यमस्ति, यच्च वक्तव्यमस्ति, तत् कृपया वदन्तु। लघु लघु वा कानिचन वाक्यानि, संस्कृतवाक्यानि अवश्यं सर्वे वदन्तु, तेन संस्कृतस्य अभ्यासः, गीतायाः अभ्यासः, एवं विविधः अपि अभ्यासः अस्माकं सिद्ध्यति। सर्वान् प्रणम्य धन्यवादान् वितीर्य अहं विरमामि। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं वरस्मै नारायणायेति समर्पयामि। ॐ तत्सत्। अस्तु, धन्यवादः महोदय, अत्युत्तमम् अस्ति, अत्युत्तमम् अस्ति। वयं तु सर्वे अदृष्टवन्तः,
सौभाग्यवन्तः इति अहं वक्तुम् इच्छामि। भवन्तः मुखेन वयं भगवद्गीता भाषणं भगवद्गीता भगवद्गीतायाः विशेषप्रवचनं श्रोतुं शक्तवन्तः। धन्यवादः महोदय। अत्र कोऽपि प्रश्नं कर्तुं शक्यते वा महोदय? प्रश्नोत्तर वर्गः इति वक्तुं शक्नुमः वा महोदय? हरि ओम्, हरि ओम्, हरि ओम्, हरि ओम्, नमस्काराः महोदय, वदन्तु सर्वेभ्यः नमस्काराः। वदन्तु वदन्तु, मम नाम नागलक्ष्मी महोदय। वदतु वदतु, नमस्ते मा। साधु आहारम् इत्युक्ते किमस्ति अहं दातुम् इच्छामि। हरि ओम्। हरि ओम्। साधु आहारम् इत्युक्ते किम् आहारम् इति ज्ञातुम् इच्छामि महोदय। साधु इति नास्ति, सात्विकः आहारः। आम् आम्, क्षम्यतां, सात्विक आहारं ज्ञातुम् इच्छामि किं किम् अस्ति इति अहम्। किं किमिति तत्र स्पष्टता कापि नास्ति खलु, तस्य तात्पर्यं किम्? एषः विषयः अन्यतः अवगन्तव्यः। तत्र धान्यानि अस्माकं मुख्यः आहारः, सत्यं खलु? अहम् एकनिमिषं सम्भाषणं करिष्यन् इच्छामि, करिष्यामि वा? अवश्यम् अवश्यं। मम आरोग्यं सम्यक् नास्ति महोदय। अहं भाग्यनगरे वसामि, आयुर्वेदं स्वीकृतवती अहम्। अत्र वैद्यः उक्तवान् मिलेट्स् नाम चिरुधान्यालु नाम इति खादतु इति, रिसिप्ट् मध्ये दत्तवान्। अहं 2 मासात् खादितवती, किञ्चित् आरोग्यं सम्यक् अस्ति महोदय। इदानीन्तनकाले ब्रेक्फास्ट् वा मध्याह्नं वा सायङ्कालं वा रात्रि वा इति चत्वारः समये सर्वेषु स्वीकुर्मः इति अहम् अहं चिन्तयामि, मन्यतां, किञ्चित् अशुद्धवाक्यानि आगच्छति पदानि। एतत् कारणेन अहं चिन्तितवती मिलेट्स् नाम चिरुधान्यानि खादित्वा प्रतिदिनं संस्कृतमेव किमपि पाठानि पठन्तेन समयं बहूनि मिलति इति अहं चिन्तयामि महोदय। उत्तमम् उत्तमम्। एतत् कारणं भवन्तः दृष्टि किमर्थं మీకు చెప్పాలని చాలా చాలా సంతోషం, చాలా సంతోషం, బహు ఉత్తమం. అత్ర ఆహారస్య సాత్వికాః పదార్థాః కే ఇది విషయే, ఏ ఆయుర్వేదం జానంతి ఏ చ రసశాస్త్రం ఆహారశాస్త్రం జానంతి తే ఏవ ప్రమాణం వదేయుః. అస్మాకం యః నిత్యం ఆహారః తత్ర రాజసత తామసత పదార్థభేదేన ప్రాయః న భవతి. సర్వాణి ధాన్యాని సాత్వికాన్యేవ, ధాన్యేషు సాత్వికత రాజసత తామసత న భవతి. కించ మసాలారూపేణ తత్ర యద్ మేలయామః తేషాం నిర్మాణస్య యః విధిః. పునః సంసర్గాది దోషాః తైః
तेषां राजसत्वं तामसत्वं भवति। आरोग्यरक्षणार्थं वैद्याः यत् निर्दिशन्ति सः आहारः अस्माभिः अङ्गीकर्तव्यः पथ्यरूपेण। पथ्यसेवनम् आरोग्यप्राप्तये। एषः तु प्रतिदिनं ते अध्यात्मविषयः, स्वीकृत्य क्षम्यताम्। अध्यात्मे अस्य विषयस्य एतावदेव चिन्तनम्। आहारविषये अधिकं चिन्तनम् आयुर्वेदे भवति। तत् आयुर्वेदज्ञान् वयं पृष्ट्वा ज्ञास्यामः। अस्तु वा? एतत् चिरुधान्यानि खादित्वा आरोग्यं सम्यक् अस्ति, किन्तु समयः अपि एतत् खादेन, बिस्केट् खादेन, किमपि खादेन न चिन्तनं न आगच्छति महोदय, सत्यम्। एतत् अहं दृष्टवती। अस्तु अस्तु। प्रातःकाले किञ्चित् जावरूपेण आहाररूपेण स्वीकृत्य अटवीप्रान्ते वनप्रान्ते जनाः अस्ति किल, ते जाव इति स्वीकृत्य ते कार्यं करिष्येन गच्छन्ति। सत्यं सत्यं। सायंकाले आगत्य आगत्य किमपि अस्ति ते खादति, निद्रां स्वीकुर्वन्ति। सत्यं सत्यं सत्यम्। द्वारमेव ते एतत् चिरुधान्यानि स्वीकुर्वन्ति, एतत् सत्यं अहं सत्यं सत्यं। दृष्टवन्ति। अस्तु अस्तु, उत्तमम् उत्तमम् उत्तमम्। समाजे अपि अस्ति चेत् किञ्चित् सम्यक् उत्तम उत्तममार्गम् अपि गमिष्यन्ति इति अहं चिन्तयति। ओम् ओम् कामान् अवश्यम् अवश्यम्। कामान् अपि अस्ति किल, बिस्केट् वा कूल् ड्रिङ्क् वा किमपि धान्यं स्वीकृत्य, पिज़्ज़ा वा बर्गर् वा किमपि चिरुधान्यान् स्वीकृत्य आरोग्यं सम्यक् नास्ति, सम्यक् अस्ति चेत् किमपि कार्यं कुर्मः किल अस्तु महोदय। महोदय, धन्यवादः महोदय। अस्तु, धन्यास्मि महोदय। अस्तु, अन्य कोऽपि जनाः प्रष्टुम् इच्छति चेत् कृपया प्रश्नं करोतु। महोदय नमस्कारः। महोदय, स्थिरा आहारः के के? हरि ओम्। तदेव मया पूर्वमेव कथितम्, अस्मिन् विषये आयुर्वेदज्ञाः एव प्रष्टव्याः। आयुर्वेदपण्डितुलु दीनिकोसं మనము ఆయుర్వేదాన్ని ఆశ్రయించాలి। ఆయుర్వేదంలో ఆహారాధ్యాయః అని ప్రకరణం ఉంది, దాంట్లో ఋతుపరంగా తర్వాత వయస్సు పరంగా అవస్థాపరంగా దేశపరంగా ఎవరికి ఏ ఆహారం ఉత్తమమని ఆరోగ్యపరంగా చెప్తారు। ఆ విషయం ఆయుర్వేదం నుంచి నేర్చుకోవాలి, ఇది అధ్యాత్మ శాస్త్రం। ఇక్కడ సామాన్యంగా భగవంతుడికి నైవేద్యానికి ఏదైతే పనికి వస్తుందో అదే సాత్విక ఆహారం అని మనము భావించాలి। మేధ్యత్వం దీనికి ఉందో, భగవంతుడికి నైవేద్యానికి ఏదైతే పనికి వస్తుందో అది సాత్విక ఆహారం అని తీసుకుంటే సరిపోతుంది। ఇది భగవద్గీత ఆహార శాస్త్రం కాదు, భగవద్గీత అధ్యాత్మ శాస్త్రం। అందువలన ఆ విషయానికి మరీ విస్తారంగా ఇక్కడ ఆలోచించడం అనవసరం। మీరు ఏం తినాలి అని ఇక్కడ వారు చెప్పట్లేదు, ఏం తినకూడదు, ఎటువంటిది ఏం తినకూడదు అది కూడా చెప్పలే, ఎటువంటిది తినకూడదు అనేది మాత్రం చెప్పారు। ఎటువంటిది అంటే కట్వంల లవణ తృష్ణ తీక్ష్ణ రుక్ష విదాహి, ఇటువంటి పదార్థాలు తినకండి, అది అతి కటు అతి ఉష్ణం ఏదైనా ఉండవచ్చు,
అతి ఉష్ణం ఏదైనా సరే అది రాజసం, అతి ఆమ్లం ఏదైనా సరే అది బియ్యం అయినా సరే గోధుమలో అయినా సరే చిరుధాన్యాలు అయినా సరే ఏదైనా సరే. అంతవరకే ఇక్కడ నిషేధం ఏంటి అనేది చెప్పారు, విధి ఏంటి అనేది అది వేరే విషయం, అది ఆధ్యాత్మ శాస్త్ర విషయం కాదు. సో ఇక్కడ ఆ విషయం మనము పక్కకి పెట్టి ఆధ్యాత్మ చర్చకి వెళితే బాగుంటుంది. ఇక్కడ సాత్వికం రాజసం తామసం అనేది ముఖ్యంగా శ్రద్ధామయోయం పురుష ఈ 17వ అధ్యాయం యొక్క ప్రధాన తాత్పర్యం ఎక్కడ అంటే శ్రద్ధామయోయం పురుష ఈ వాక్యంలోనే ప్రధాన తాత్పర్యం. అంటే అర్జునుడు అడిగిన ప్రశ్నానికి అర్జునస్య ప్రశ్న షష్ఠాధ్యాయస్య అంతే యత్ భగవతా ప్రతిపాదితం అస్తి తేన భీత స తత్ర పశ్యతు పంచమ పంచదశ అధ్యాయే షోడశాధ్యాయే కుత్రాపి అర్జునస్య ప్రశ్న ఇవ నాస్తి. ప్రాయః తృతీయ త్రయోదశ చతుర్దశ అధ్యాయే ఏకవారం అర్జున ఉవాచ ఆగచ్చతి, పునః పంచదశ అధ్యాయే అర్జున ఉవాచ నాస్తి, షోడశ అధ్యాయే అర్జున ఉవాచ నాస్తి. భగవాన్ స్వయమేవ సర్వం ప్రతిపాదయన్ అకథయత్, భగవత కథనం శ్రుత్వా అంతే సహా భయగ్రస్తో జాత జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుమిహార్హసి. అత్ర అధ్యాయ సమాప్త. శాస్త్ర విధానోక్తం జ్ఞాత్వా కర్మ కర్తుమిహార్హసి, తర్హి శాస్త్ర విధానం అజ్ఞాత్వా యాని కర్మాణి భవంతి దేశాం కా గతి కిం తే సర్వేపి నరకే ఏవ గచ్చంతి వా ఇతి తస్య భయం మనసి. తదర్థం తస్య ప్రశ్న ఏ శాస్త్ర విధి ముత్సృజ్య తదర్థం ప్రశ్నస్యాపి నామ అధ్యాయస్య ఆరంభ కథం ఇది పశ్యదు. ఏ శాస్త్ర విధి ముత్సృజ్య యజంతే యజంతే, అందరూ పూజ చేస్తున్నారు, అందరూ హోమాలు దానాలు చేస్తున్నారు, కానీ శాస్త్ర విధి ముత్సృజ్య, మరి వాళ్ళతో శ్రద్ధ లేదు అంటే అట్లా కూడా కాదు, శ్రద్ధ కూడా ఉంది, శ్రద్ధయాన్విత, కానీ వాళ్ళ నిష్ఠ ఎక్కడ అంటే ఏంటి, గణపతి నవరాత్రం వస్తే అందరూ గణపతి గణపతి అని ఆనడం అటు వెళ్తూ ఉంటారు, అటు శబరిమలై ప్రసంగం వస్తే అందరూ అటే వెళ్తారు, సాయిబాబా మనసుకు వస్తే అందరూ షిరిడికే వెళ్ళిపోతారు, మరి వాళ్ళ నిష్ట ఎక్కడ? వ్యక్తి వేరే కాదు, ఒకే వ్యక్తి గణపతి అప్పుడు గణపతిని అలాగే పూజిస్తాడు, అప్పుడు అక్కడ అలాగే ఇక్కడ అలాగే ఇక్కడ అలాగే, మరి అటువంటి స్వేచ్ఛగా స్వేచ్ఛయా ఏ ఇతస్తత ధావంతి తేషాం కా నిష్ఠ, తేషాం నిష్ఠ సాత్వికీ వా రాజసీ వా తామసీ వా ఇది అర్జునస్య ప్రశ్న. తదర్థం భగవతః సమాధానం, సప్తదశ అధ్యాయస్య బలం సర్వమపి ఆరంభేయే చత్వారః శ్లోకాః, ప్రథమః ప్రశ్నస్య తదనంతరం సిద్ధాంతస్య త్రయ శ్లోకాః, తత్రైవ సర్వం బలం, తతః పరంతు కేవలం వివరణమేవ. ఇది ముఖ్యః విషయః, ఆరంభేయ అస్తి తత్రైవ చర్చా భవతు, సహా ఏవ ముఖ్యతః చర్చాంశ చర్చా విషయ ఇది అహం మన్యే. ఇతోపి కేపి వక్తుం జ్ఞాతుం ఇచ్చంది ప్రష్టుం ఇచ్చంది, తత్ర కేవలం ప్రష్టవ్యం ఇత్యేవ నాస్తి, ఉట్టి అడగాలి అని కాదు, మీ మనస్సులో ఏదైనా చెప్పాలి అని ఈ అధ్యాయం గురించి చెప్పండి అని, అలాగే ముఖ్యంగా సంస్కృతంలో చెప్పాలి అంటే చాలా సంతోషం, మన సంస్కృత భాషణ కౌశలం వర్ధిల్లాలి. సంస్కృతంలో 4 వాక్యాలు 4 ముక్కలు నేను ధైర్యం చేసి చెప్తాను అని అందరూ ముందుకు రావాలి అని కోరిక ఇక్కడ. మంచి మంచి, ధన్యవాద మహోదయ. అస్తు, అన్య కోపి సంస్కృత భాషయ ప్రష్టం శక్యతే చేత్ సమీచీనం భవతి.
कृपया अग्रे आगच्छन्तु। नमस्ते महोदय। नमस्ते नमस्ते। नमस्कार। आगामी भानुवासरे अपि भवतः भगवद्गीतायाम् अस्ति वा? तदिदानीम् अहं न जाने, तत्र कृपालुवर्यः किम् इच्छति, प्रभाकरशर्ममहोदयः किम् इच्छति, तदनुसारं भानुवासरे अस्ति चेत् सम्यक् ज्ञातुम् इच्छामि। विश्वेश्वरराव महोदय, महोदय, अहं तु मन्ये अहं बहुत्र भवन्तं पश्यामि, अत्यन्तं श्रद्धया भवतः कालयापनं, श्रवणं, कीर्तनं, स्मरणम् इत्यादि रूपेण जायमानमस्ति। क्वचित् भवान् वक्ता भवतु इति मम निवेदनम्। वयमपि ज्ञातुमिच्छामः भवतः प्रतिपादनं कथं भवति, भवतः यतोहि पिण्डे पिण्डे मतिर्भिन्ना। अहं प्रयत्नं कृतवान् अस्मि। अस्तु, उत्तमम् उत्तमम्, धन्यवादः महोदय। तत्र तु कृपालुमहोदयस्य तथैव दुर्बलप्रभाकरवर्यस्य द्वयोः अनुरोधेन अहं प्रतिवारं संस्कृतभारती कार्यक्रमः सत्यं सत्यम् अहं पश्यामि पश्यामि। अस्तु महोदय, धन्यवादः। धन्यवादः। हरिकुमारी महोदय प्रष्टुम् इच्छति वा? సార్ ఐ కుడ్ నాట్ ఆస్క్ ఇన్ ట్రాన్స్లేట్ సార్ సారీ తెలుగులో అడగలుగుతారా? అదే ఇప్పుడు ఆయన చెప్పారు కదా, ఈ విధంగా ఇలాంటిది వింటూ ఉంటే సంస్కృత్ అర్థం అవుతా ఉంది నాకు బాగా. అది ఇంతకు ముందు సంస్కృత్ నాకు అర్థం కాదు అనుకునేదాన్ని. సంతోషం సంతోషం. ఈరోజు 90% చక్కగా అర్థమైంది. అంటే దీని అర్థం ఏంటి అంటే జయతు సంస్కృతం, జయతు భారతం. చాలా సంతోషం. మీకు నాకు మీరు నాకు అంటే నేను చెప్పేది మీకు అర్థం అవుతుంది అనేది నాకు ఒక విజయం. చాలా సంతోషం మహోదయ. దుర్బల గురువర్యస్య ఛాత్ర. సత్యం సత్యం, జానామి జానామి. మాకు అందరికీ కూడా అర్థం అవుతోందండి, మాట్లాడలేకపోతున్నాం అంతే. పర్వాలేదు, పిల్లలకి కొంచెం చెప్పగలుగుతాం అది ఇలా రాయండి అలా రాయండి అని సంస్కృతంలో, కానీ అది చెప్పడం మాట్లాడడమే ఇప్పుడు నేర్చుకోవాలన్నమాట. వినగా వినగా వస్తుంది అనిపిస్తోంది. అస్తు భగిని. మాట్లాడడం రాని వాళ్ళు అందరూ కూడా సంస్కృత భారతి వాళ్ళు నడుపుతున్నటువంటి దశదిన శిబిరానికి వెళ్ళండి. ఒకసారి వెళ్ళండి, రెండుసార్లు వెళ్ళండి, మూడుసార్లు వెళ్ళండి. అలా వెళ్ళగా వెళ్ళగా మీకు మొట్టమొదటిసారి మీరు శ్రద్ధగా చేస్తే వచ్చేస్తుంది, లేకపోతే ఇంకోసారి వెళ్ళండి. సో ఆ రకంగా వచ్చి మీకు సులభంగా వచ్చేసిన తర్వాత మనం కాపరివర్యుల యొక్క ప్రవచనాలు వింటూ ఉంటే కనుక ఇంకా బాగా అర్థమవుతుంది, మనం సులువుగా ప్రశ్నలు కూడా వేయగలుగుతాం. సరే, మీకు ఏదైనా దశదిన శిబిరాలు ఎక్కడ జరుగుతున్నాయి, ఏంటి విషయాలు తెలియాలనుకుంటే కనుక సంస్కృత భారతి .in అన్నటువంటి వెబ్సైట్కి వెళ్ళి, అక్కడ స్టేట్ వెబ్సైట్ అని ఉంటుంది, దానికి వెళ్ళి తెలంగాణ స్టేట్కి వెళ్ళండి. స్టేట్ వెబ్సైట్ అని వెళ్ళగానే అక్కడ చాలా స్టేట్స్ కనిపిస్తాయి. తెలంగాణ వెబ్సైట్ మీరు చూస్ చేసుకుంటే కనుక అక్కడ దశదిన శిబిరం మనకు కనిపిస్తుంది. అక్కడ క్లిక్ చేస్తే దశదిన శిబిరం ఎక్కడ జరుగుతున్నాయో తెలుస్తుంది మీకు. ఆన్లైన్ లో కూడా జరుగుతున్నాయి ఈ మధ్య. అదే ఆన్లైన్ లో ఒక క్లాస్ అటెండ్ అయ్యాను నేను. అంటే మా పిల్లాడు 8th చదువుతున్నాడు. ఇంతకు ముందు మేము మా పిల్లలకి నేర్పాను, కానీ అంత ఊరికే క్వశ్చన్ ఆన్సర్స్ చెప్పడం వరకే వచ్చేది. అమ్మా సరేను, అది ఓన్లీ సూచన వరకే. ఈ భగవద్గీత ప్రవచన కార్యక్రమం మనం ముందుకు తీసుకెళ్దాము. మీకు ఏదైనా అనుమానాలు ఉంటే, ప్రశ్నలు ఉంటే దశదిన శిబిరం గురించి సమూహంలో మీరు ప్రశ్న పెట్టండి, నేనే సమాధానం చెప్తాను. సరే, థాంక్స్. అస్తు.
सनातन धर्म इति नाम अस्ति अत्र भवतः नाम ज्ञातुम् इच्छामि मम नाम आनन्दकुमारः महोदय भगवद्गीताया सनातनधर्मं वा ज्ञातुं बहु इच्छामि किं करोमि इति बोधयति वा सनातनधर्मविषये तु अत्र वेदसंस्कृतसमिति संस्थायाः शिक्षणमस्ति अतः एव अत्र समूहे वेदसंस्कृतसमिति इति समूहमस्ति खलु तत्र कृपया वार्तां प्रेषयतु समाधानं झटिति आगच्छति महोदय भवती अस्ति वा वेदसंस्कृतिसमिति वाट्सप् समूहे भवती अस्ति वा नास्ति वा एकवारम् अहम् एम् ए संस्कृतं करोमि द्वितीयवर्षं लिखितवती आरोग्यं सम्यक् नास्ति चेत् अहं पुनः त्रयपरीक्षा वा अहं रिसल्ट्स् आगत्य चिन्तयामि अस्तु महोदय भवती समूहे अस्ति वा नास्ति वा वेदसंस्कृतवती महोदय अस्तु अस्तु भवत्याः दूरवाणीसङ्ख्यां ददातु अहं सम्पर्कं करिष्यामि अत्र स्थापयन्तु महोदय चाट् मध्ये स्थापयन्तु अहं स्वीकृत्य सम्पर्कं करिष्यामि इदानीम् आम् अत्र स्थापयन्तु महोदय चाट् मध्ये स्थापयन्तु अस्तु अन्य कोऽपि प्रश्नः नास्ति चेत् समापनं कुर्मः काकेल्ल प्रभाकरराव् महोदय वक्तुम् इच्छन्ति वा अस्तु समापनं कुर्मः अस्तु धन्यवादः रत्नं महोदय किमपि वक्तुमिच्छति वा रत्नं महोदय वड्लमूडि आं महोदय आं महोदय अहं हरिः ओं मम नाम वड्लमूडिरत्नम् अद्य भाषणं बहु सुलभम् अस्ति अहं प्रतिदिनं श्री आनन्दकुमारः कुमार आचार्यः बोधयति भगवद्गीताश्लोकाः तात्पर्यः सहित तेलुगुभाषायां पाठयामि पठितवती अद्य संस्कृतभाषायां सप्तदश अध्यायाः बोधनं अहं सुलभं सुलभरीतिः अर्थवन्ति ग्रहणं कृतवती धन्यवादः अस्तु धन्यवादः महोदय अस्तु सर्वेषां प्रति धन्यवादान् व्यवहरामि अस्तु आगच्छन्तु विशालाक्षी महोदये समापनश्लोकान् कृपया पठन्तु ॐ स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महीं महिषाः गोब्राह्मणभ्यः शुभमस्तु नित्यं लोकाः समस्ता सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथ्वी सस्यशालिनी देशोऽयं क्षोभरहितः ब्राह्मणः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदांशतम् सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु
मा कश्चित् दुःख भाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। सर्वे जना सुखिनो भवन्तु। स्वस्ति। अस्तु, धन्यवादः महोदय। अस्तु, सर्वेषां प्रति अहं प्रार्थयामि। जनगणमन इति राष्ट्रीयगीतम् अहं गायामि। कृपया म्यूट् मध्ये एव तिष्ठन्तु, किन्तु गायन्तु इति प्रार्थयामि। जनगणमन अधिनायक जय हे भारत भाग्य विधाता। पंजाब सिंधु गुजरात मराठा द्राविड उत्कल वंगा। विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा। तव शुभ नामे जागे तव शुभ आशीष मागे। गाहे तव जय गाथा। जन गण मंगल दायक जय हे भारत भाग्य विधाता। जय हे जय हे जय हे जय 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 हे। जय हिंद। जय श्री राम। जय श्री स्वस्ति। जय हिंद। जय हिंद।